ॐ नमो भगवते वासुदेवाय। सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलमादौ लोकसिसृक्षया यस्याम्भसि शयानस्य योगनिद्रां वितन्वतः नाभिहृदाम्बुजादासीद् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितं पश्यन्त्यदो रूपमदभ्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतं सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यं वरकुण्डलोल्लसत् एतन्नानावताराणां निधानं बीजमव्ययम् यस्यांशांशेन सृज्यन्ते देवतिर्यङ्नरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचारदुश्चरं ब्रह्मा ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायास्य रसातलगतां महीम् उद्धरिष्यन्नुपादत्तयज्ञेशः सौकरं वपुः तृतीयमृषिसर्गं च देवर्षित्वमुपेत्य सः तन्त्रं सात्वतमाचष्टनैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकलासर्गे नरनारायणावृषि भूत्वात्मोपशमोपेतमकरोद्दुश्चरन्तवः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यं तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वं वृतः प्राप्तो नसूयया आन्वीक्षिकीमलर्काय प्रह्लादादिभ्यवूचिवान् ततः सप्तम आकूत्यां रुचेर्यज्ञोऽभ्यजायत स यामाद्यैः सुरगणैरपात् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यान्तु नाभेर्जातवुरुक्रमः दर्शयन्वर्त्मधीराणां सर्वाश्रमनमस्कृतम् ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धे मामोषधीर्विप्रास्तेनायं सवुषत्तमः रूपं स जगृहे मात्स्यं चाक्षुषो दधि संप्लवे नाव्यारोप्य महीमय्यामपाद्वैवस्वतं मनुं सुरासुराणामुदधिं मथ्नतां मन्दराचलं दध्रे कमठरूपेण पृष्ठयेकादशे विभुः धान्वन्तरं द्वादशमं त्रयोदशममेव च अपाययत्सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितं ददारकरजैर्वक्षस्यैरकां कटकृद्यथा पञ्चदशं वामनकं कृत्वा गादध्वरं बलेः पदत्रयं याचमानः प्रत्यादित्स्वस्त्रिभिष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृत्वः कुपितो निःक्षत्रामकरोन्महीम् ततः सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरोः शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवानहरध्वरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धो नाम्नाजनसुतः कीकटेषु भविष्यति अथासो युगसन्ध्यायां दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतिः अवताराह्यसङ्ख्येया हरेः सत्त्वनिधेर्द्विजाः यथा विदासिनः कुल्याः सरसस्युः सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महौजसः कलाः सर्वे हरेरेव सप्रजापतयस्तथा
एते चां सकलाः पुंसः कृष्णस्तु भगवान् स्वयं इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे जन्मगुह्यं भगवतो य एतत्प्रयतो नरः सायं प्रातर्गृणन् भक्त्या दुःखग्रामाद्विमुच्यते एतद्रूपं भगवतो ह्यरूपस्य चिदात्मनः मायागुणैर्विरचितं महदादिभिरात्मने यथा नभसि मेघौ घोरेणुर्वा पार्थिवो निले एवं द्रष्टरि दृश्यत्वमारोपितमबुद्धिभिः अतः परं यदव्यक्तमव्यूढगुणव्यूहितम् अदृष्टाश्रुतवस्तुत्वात् सजीवो यत्पुनर्भवः यत्रे मे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्ययात्मनि कृते इति तद्ब्रह्मदर्शनम् यद्देशोपरता देवी माया वैशारदीमतिः सम्पन्न एवेति विदुर्महिं निस्वे महीयते एवं जन्मानि कर्माणि ह्यकर्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदं विश्वममोघलीलसृजत्यवत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातुरवैति जन्तुः कुमनीष ऊतीः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नरचर्यामि वाज्ञः स वेदधातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्गपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अथेह धन्या भगवन्त इत्थं यद्वासुदेवेऽखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्तवुग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यं स्वस्त्यजनं महत् तदिदं ग्राहयामास सुतमात्मवताम्बरम् सर्ववेदेतिहासानां सारं सारं समुद्धृतम् स तु संश्रावयामास महाराजं परीक्षितं प्रायोपविष्टं गङ्गायां परीतं परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेष पुराणार्कोऽधुनोदितः तत्र कीर्तयतो विप्रा विप्रऋषेर्भूरि तेजसः अहं चाध्यगमन् तत्र निविष्टस्तदनुग्रहात् सोऽहं वश्रावयिष्यामि यथाधीतं यथामति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने तृतीयोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।